भागवतम प्रथमस्कंदः पञ्चदशाध्यायः एवं कृष्ण सकः कृष्णो भ्रात्रा राज्ञा अभिकल्पितः नाना सकास्पदं रूपं कृष्ण विश्लेषकर्षितः शोकेन शुष्यद् वदन हृत्सरोजो हतप्रभः विभुं तमेवानुध्यायन् न शोक्नोत् प्रतिभासितुं कृष्णेन संस्तभ्य शुचः पाणिनामृज्यनेत्रयोः परोक्षेण समुन्नद्ध प्रणयोत्कण्ठकातरः सख्यां मैत्रीं सौहृदं च सारथ्यादिषु संस्मरन् नृपमग्रजमित्याह बाष्पगदगदया गिरा अर्जुन उवाच वञ्चितोऽहं महाराज हरिणा बन्धुरूपिणा येन मे परितं तेजो देवविस्मापनं महत् यस्य क्षणवियोगेन लोको ह्य प्रियदर्शनः उक्तेन रहितो ह्येषः मृतकः पोढते यथा यत्संशयाद्रूपदगेहमुपागतानां राज्ञां स्वयंवरमुखे स्मर दुर्दमादां तेजोरितं खलु मयाभिहतश्च मत्स्यः सज्जीकृतेन धनुयाधिगता च कृष्ण यत्संशयाद्रुपदगेहमुपागतानां राज्ञां स्वयंवरमुखे स्मर दुर्मदानां तेजोरितं खलु मयाभिहतश्च मत्स्यः सज्जीकृतेन धनुषाधिगता च कृष्ण यत्संनिधा बहुमुखाण्डवमग्नहोन्दा मिन्द्रं च समरगणं तरसा विजित्य लब्धा सभा मया कृताद्भुतशिल्पमाया दिग्भ्योरन्नुपतयो बलिमध्वरेते यत्तेजसा नृपशिरोहोऽङ्घ्रिमहोन्मखार्थे आर्योऽनुजन्तवगजायुतसत्त्ववीर्यः तेनारितः प्रमथनाथमथाय भूपा यन्मौचितास्तदयनयन् बलिमध्वरेते पत्न्यास्तवधिमथ क्लप्तमहाभिषेक श्लाघिष्टचारुकवरं कितवैः सभायां स्पृष्टं विकीर्य पदयोः पतिताश्रुमुख्या यस्तत्स्त्रियो कृतहते स विमुक्तकेशः यौनो जुगोपवनमेत्य दुरन्तकृच्छाद् दुर्वाससोहुरिभिहिताद् युतप्रभुगयः साकान्नशिष्टमुपयुज्य यतस्त्रिलोकीं तृप्तामस्तसलिले विनिमग्नसङ्गः यत्तेजसाथ भगवान् युधिशूलपाणि विस्मापितः स गिरिजोऽस्त्रमदग्निजङ्मे अन्योऽपि चाह ममुनैव कलेवरेण प्राप्तो महेन्द्रभवने महदासनार्धम् तत्रैव मे विहरतो भुजदण्डयुग्मम् गाण्डीवलक्षणमरातिबधाय देवः सेन्द्राः श्रीतयदनुभाविता माजमीड तेनाह्यमद्यमुषितः पुरुषेण भूम्ना यद्मान्दवः कुरुबलाद्धिमनस्तपार मेको रथेन ततरेऽहमतार्य सत्तम् प्रत्यारितं बहुधनं च मया परेषां तेजस्पदं मणिमयं चरितं शिरोभ्यः यो भीष्मकर्णगुरुसचाल्य च मुद्वसभ्रः राजन्यवर्षरथमण्डलमण्डितासु अग्रे चरो मम विभो रथयूथपाना मायूर्मनांसि च दृशा सह ओज आर्चत् यद्दौ सुमा प्रणिहितं गुरुभीष्मकर्णान् नृप्तिर्गतसालसैन्दवबालिकाद्योः अस्त्राण्यमोषमहिमानि निरूपितानि नोपस्पृशुनिर्हरिदासमिवासुराणि सौत्यवृतः कुमतिनास्मद ईश्वरो मे यत्पादपद्ममभाय भजस्ति भव्यः मांसान्त्रवाहमरयो रथिनोऽभिविष्टं न प्राहरन् यदनुभावनिरस्तचित्तः नर्मान्युदाररुचिरा तस्मि शोभितानि हे पार्थ हे अर्जुन सखे कुरु नन्दनेति सञ्जल्पितानि नरदेव हृदि स्पृशाणि स्मर्तु लुथण्टि हृदयं मम माधवस्य
सय्या सनाटन विखत न भोजनादि सैक्याद्वयस्य ऋतवानिति विप्रलब्धः सख्युः सखेव प्रीतिवत्तनयस्य सर्वं सेहे महान्महितया कुमतेरघं मे सोऽहं नृपेन्द्ररहितः पुरुषोत्तमेन सख्या प्रियेण सुहृदा हृदयेन शून्यः अध्वानुरुक्रमपरपरिग्रहमङ्गरक्षन् गोपैरसद्भिरबलेव विनिर्जितोऽस्मि तद्वै धनुस्त इषवः सरथो हयास्ते सोऽहं रथिनिपतयो यत आनमस्ति सर्वं क्षणेन तदबुधि सदि सरितक्तं तस्मान्हुतं कुहकराद्धमिवोक्तमुद्यम् राजंस्तयाभिपृष्टानां सुहृदाम्नः सुहृत्पुरे विप्रसापविमूढाङ्नां निघ्नतां मुष्टिभिर्मितः वारुणीं मदिरां पीत्वा मदोन्मथितचेतसाम् अजानतामिवानोन्यं चतुःपञ्चावशेषितः प्रायेणैतद्भगवत ईश्वरस्य विचेष्टितं मिथो निघ्नन्ति भूतानि भावयन्ति च यन्मितः जलौकसां जले यद्वन् नहन्ते दस्तप्णीयसः दुर्बलान्वलिनो राजन् महान्तो वलिनो मिथः एवं बलिष्ठैर्यदुभिर्महद्भिरितरान् विभुः यदुन् यदुभिरान्नोन्यं भूभ्यारान् सञ्चहारः देशकालार्थयुक्तानि रीत्यापोपमसानि च हरन्ति स्मरतश्चित्तं गोविन्दं विहितानि मे सूत उवाच एवं चिन्तयतो जिष्णुः कृष्णपादसरोरुहुं सौहार्देनातिगाढेन शान्तासीद् विमला मतिः वासुदेवाङ्घ्रनुध्यान परिबृंहीतररंहसा भक्त्या निर्मथिताशेष कषाये धीसनोऽर्जुनः गीतं भगवता ज्ञानं यत्यत्सङ्ग्राममूर्धनि कालकर्मतमोरुद्धं पुनरध्यगमद्विभुः विशोको ब्रह्म सम्पत्त्या सङ्च्छिन्नद्वैतसंशयः लीनप्रकृतिर्नैगुण्याद् दलिङ्गत्वादसम्भवः निशम्य भगवान्मार्गं संस्थां यदुकुलस्य च स्वपथाय मतिं चक्रे निभृतात्मा युधिष्ठिरः प्रथाप्यनुसृत्य धनञ्जयेदितं नासं यदूनां भगवद्गतिं च ताम् एकान्तभक्त्या भगवत्यधोक्षजे निवेशितात्मोपररामसंसृतेः यया हरद्भुवो भारं तां तनुं विजहावजः कण्टकं कण्टकेनैव द्वयं चापि सितुः समं यथा मत्स्यादिरूपाणि धत्ते जह्याद् यथा नटः भूभारः क्षपितो येन जहौ तच्च कलेवरम् यदा मुकुन्दो भगवानि मां महीं जहौ स्वतन्वा श्रवणीय सत्कथः तदा हरे वा प्रतिबुद्धचेतसा मधर्महेतुः कलिरन्ववर्तत युधिष्ठिरस्तत्परिसर्पणं बुधः पुरे च राष्ट्रे च गृहे तथात्मनि विभाव्य लोभानृतजिह्महिंसना द्यधर्मचक्रं गमनाय पर्यधात् स्वराट्पौत्रं विनयेन मात्मनः सुसमं गुणैः तोय निव्यः पतिं भूमे रभ्य सिञ्चद् गजाभये मथुरायां तदा ब्रजं सूरसेनापतिं ततः प्राजापत्यं निरपेष्टिमग्निनपि वदीश्वरः विसृज्य तत्र तत्सर्वं दुकूलवलयादिकं निर्ममो निरहङ्कारः सङ्च्छिन्ना शेषबन्धनः वाचं जुहाव मनसि तत्प्राण इतरे च तं मृत्यावपानं सोत्सर्गं तं पञ्चत्वे भजोऽहवित् त्रित्वे हुत्तार्थपञ्चत्वं तच्चैकत्वे जुहोन्मुनिः सर्वमात्मान्यजुहविद् ब्रह्मान्यात्मानमव्यये चीरवासा निराहारो बद्धवाङ्मुत्तमूर्धजः दर्शयन्नात्मनोरूपं जणोन्मत्तपिशाचवत् अनापेक्षामाणो निरगादशृण्वन् बधिरो यथा उदीचिं प्रविवेशाशां गतपूर्वां महात्मभिः
हृदि ब्रह्म परं ध्यायन् नावर्तेत यतो गतः सर्वे तमनु निजर्गुर्भ्रातरः कृतनिश्चयः कलिनाधर्ममित्रेण दृष्ट्वा स्पृष्टः प्रजा भुवि ते साधु कृत सर्वार्था ज्ञात्वा त्यान्तेकमात्मनः मनसा धारयामासु वैकुंठ चरणाम्बुजं तद्ध्यानोन्द्रितया भक्त्या विशुद्धधीषणः परे तस्मिन् नारायणपदे एकान्तमतयो गतिम् अबापुर्दुरबाप्यां ते असद्भिर्विषयात्मभिः विधूतकल्मषास्थानं विरजेनात्मनैव हि विदुरोऽपि परित्याज्य प्रभासे देहमात्मवान् कृष्णावेशेन तच्चित्तः पृथिवी स्वक्षयं ययो द्रौपदी च तदाज्ञाय पतिनामनपेक्षतां वासुदेवे भगवती योकान्तमतिरापतम् यः श्रद्धयैतद्भगवत्प्रियाणां पाण्डोः सूतानमिति सम्प्रयाणम् शृणोत्यलं स्वस्तयनं पवित्रं लब्धा हरो भुक्तिमुपैति सिद्धिम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्दे पाण्डवस्वर्गाहरणं नाम पञ्चदशोऽध्यायः।